श्रीकुलदेवीस्तोत्रम् ॐ नमस्ते कुलदेवी कुलाराध्याकुलेश्वरी कुलसंरक्षणी माता कौलिकज्ञानप्रकाशिनी वन्दे श्रीकुलपूज्या कुलाम्बाकुलरक्षिणी वेदमाता जगन्माता लोकमाता हितैषिणी आदिशक्तिसमुद्भूता त्वया हि सम्पूर्णजगद् महाघोराम् महाघोरां त्राहिमां शरणागतम् त्रैलोक्यहृदयं शोभे देवी त्वं परमेश्वरी भक्तानुग्रहकारिणी त्वं कुलदेवी नमोऽस्तु ते करी बालानां हितकारिणी कुलवृद्धिकरी माता त्राहिमां शरणागतं चिदग्रीमण्डलसम्भूता राज्यवैभवकारिणी प्रकटितां सुरेशानि वन्दे त्वां राजगौरवं त्वदीयकुले जातः त्वामेव शरणं गतः त्वद्वत्सलोहम् आद्ये त्वं रक्ष रक्षाधुना पुत्रं देहि धनं देहि साम्राज्यं प्रदेहि मे सर्वदास्माकं कुले भूयात् मङ्गलानुशासनं कुलाष्टकमिदं पुण्यं नित्यं यः सुकृति पठेत् तस्य वृद्धिकुले जातः प्रसन्ना परमेश्वरी कुलदेवीस्तोत्रमिदं सुपुण्यं ललितं तथा अर्पयामि भवद्भक्त्या त्राहि मां शिवगेहिनी ॐ नमस्ते कुलदेवी कुलेश्वरी कुलसंरक्षणी माता कौलिकज्ञानप्रकाशिनी वन्दे श्रीकुलपूज्या कुलाम्बाकुलरक्षिणी वेदमाता जगन्माता लोकमाता हितैषिणी आदिशक्तिसमुद्भूता त्वया हि सम्पूर्णजगत् विश्ववन्द्यां महाघोरां त्राहि मां शरणागतं त्रैलोक्यहृदयं शोभे देवी त्वं परमेश्वरी भक्तानुग्रहकारिणी त्वं कुलदेवि नमोऽस्तु ते महादेवप्रियंकरी बालानां हितकारिणी कुलवृद्धिकरी माता त्राहिमां शरणागतं चिदग्रीमण्डलसम्भूता राज्यवैभवकारिणी प्रकटितां सुरेशानि वन्दे त्वां राजगौरवं त्वदीयकुले जातः त्वामेव शरणं गतः त्वत्सलोहम् आद्ये त्वं रक्ष रक्षाधुना पुत्रं देहि धनं देहि साम्राज्यं प्रदेहि मे सर्वदास्माकं कुले भूयात् मङ्गलानुशासनं कुलाष्टकमिदं पुण्यं नित्यं यः सुकृति पठेत् तस्य वृद्धिकुले जातः प्रसन्ना परमेश्वरी कुलदेवीस्तोत्रमिदं सुपुण्यं ललितं तथा अर्पयामि भवद्भक्त्या त्राहि मां शिवगेहिनी ॐ नमस्ते कुलदेवी कुलेश्वरी। कुलसंरक्षणी माता कौलिकज्ञानप्रकाशिनी वन्दे श्रीकुलपूज्या कुलाम्बा कुलरक्षिणी वेदमाता जगन्माता लोकमाता हितैषिणी आदिशक्तिसमुद्भूता त्वया हि सम्पूर्णजगद् विश्ववन्द्यां महाघोरां त्राहि मां शरणागतं त्रैलोक्यहृदयं शोभे देवी त्वं परमेश्वरी भक्तानुग्रहकारिणी त्वं कुलदेवी नमोऽस्तु ते करी बालानां हितकारिणी कुलवृद्धिकरी माता त्राहिमां शरणागतं चिदग्रीमण्डलसम्भूता राज्यवैभवकारिणी प्रकटितां सुरेशानि वन्दे त्वां राजगौरवं त्वदीयकुले जातः त्वामेव शरणं गतः त्वत्वत्सलोहम् आद्ये त्वं रक्ष रक्षाधुना पुत्रं देहि धनं देहि साम्राज्यं प्रदेहि मे सर्वदास्माकं कुले भूयात् मङ्गलानुशासनं कुलाष्टकमिदं पुण्यं नित्यं यः सुकृति पठेत् तस्य वृद्धिकुले जातः प्रसन्ना परमेश्वरी कुलदेवीस्तोत्रमिदं सुपुण्यं ललितं तथा अर्पयामि भवद्भक्त्या त्राहि मां शिवगेहिनी ॐ नमस्ते कुलदेवी कुलाराध्या कुलेश्वरी कुलसंरक्षणी माता कौलिकज्ञानप्रकाशिनी वन्दे श्रीकुलपूज्या कुलाम्बाकुलरक्षिणी वेदमाता जगन्माता लोकमाता हितैषिणी आदिशक्तिसमुद्भूता त्वया हि सम्पूर्णजगद् विश्ववन्द्यां महाघोराम् त्राहि मां शरणागतं त्रैलोक्यहृदयं शोभे देवी त्वं परमेश्वरी भक्तानुग्रहकारिणी त्वं कुलदेवी नमोऽस्तु ते करी बालानां कुलवृद्धिकरी माता मां शरणागतं चिदग्रीमण्डलसम्भूता राज्यवैभवकारिणी प्रकटितां सुरेशानी वन्दे त्वां राजगौरवं त्वदीयकुले जातः त्वामेव शरणं गतः त्वत्वत्सलोहम् आद्ये त्वं रक्ष रक्षाधुना पुत्रं देहि धनं देहि साम्राज्यं प्रदेहि मे सर्वदास्माकं कुले भूयात् मङ्गलानुशासनं कुलाष्टकमिदं पुण्यम् नित्यं यः सुकृति पठेत् तस्य वृद्धिकुले जातः प्रसन्ना परमेश्वरी कुलदेवीस्तोत्रमिदं सुपुण्यं ललितं तथा अर्पयामि भवद्भक्त्या त्राहि मां शिवगेहिनी ॐ नमस्ते कुलदेवी कुलेश्वरी कुलसंरक्षणी माता कौलिकज्ञानप्रकाशिनी वन्दे श्रीकुलपूज्या कुलाम्बाकुलरक्षिणी वेदमाता जगन्माता लोकमाता हितैषिणी आदिशक्तिसमुद्भूता त्वया हि सम्पूर्णजगत् विश्ववन्द्यां महाघोराम् त्राहि मां शरणागतम् त्रैलोक्यहृदयं शोभे देवी त्वं परमेश्वरी भक्तानुग्रहकारिणी त्वं कुलदेवी नमोऽस्तु ते करी बालानां हितकारिणी कुलवृद्धिकरी माता मां शरणागतं चिदग्रीमण्डलसम्भूता राज्यवैभवकारिणी प्रकटितां सुरेशानी वन्दे त्वां राजगौरवं त्वदीयकुले जातः त्वामेव शरणं गतः त्वत्वत्सलोहम् आद्ये त्वं रक्ष रक्षाधुना पुत्रं देहि धनं देहि साम्राज्यं प्रदेहि मे सर्वदास्माकं कुले भूयात् कुलाष्टकमिदं पुण्यं नित्यं यः सुकृति पठेत् तस्य वृद्धिकुले जातः प्रसन्ना परमेश्वरी स्तोत्रमिदं सुपुण्यं ललितं तथा अर्पयामि भवद्भक्त्या त्राहि मां शिवगेहिनी इति श्रीकुलदेवीस्तोत्रम् सम्पूर्णम्